अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः। सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः
कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं
पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली
कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य
गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिं मतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिं मतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो
लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिमतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः
क्षेत्राधिपः क्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तंभो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासना खंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओम तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिं मतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदो द्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तंभो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासना खंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओम तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायन्महागणपतिं मतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्धयो जयः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः
शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघसिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु।